अशपूर्वामृतमध्यामस्तिनाथ प्रबोधिनीं श्रियं देवीमुपह्वये शर्मा देवीर्जुषदां कांसो स्मृतामिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तातामिवोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमेघूशरणमहं देवसखकीर्तेश्वमनिना सहां प्रादुर्भूतोऽस्ते मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णामेव मालिनीं सूर्यामिरणीं लक्ष्मीं जातवेदो मावहां या श्री स्वयं सुकृतिनां भुवनेषु लक्ष्मीं फोटोग्राफर कृतधिया हृदयेषु श्रद्धा सदां कुलजनप्रभवसलज्जां तान्वानुदास परिपालय देवी विश्वं तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथाः न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस्तदनुसरणं क्लेशहरणं विधेरज्ञानेन द्रविणविरहेण लसतया विधेया सत्यत्वात् तव चरणयोर्चाच्युतिरभूत् तदेतच्छन्तव्यञ्जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुपाता न भवति परित्यक्तादेवा विविधविधसेवा कुलदया मानस्तव यदि कृपाणापि भविता निरालम्बो लम्बो दरजननिकैकम्भो वेदामृतामृतां प्रेम तस्मै ब्रह्म च ब्रह्माचार्य नैवैनं प्रणयति ब्राह्मणार्षय उत्तरे ब्राह्मणो सर्वा देवताः आदिदेवतास्ताः सर्वा वेदविधिं ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्योदिवेदे नमस्कुर्यान्न श्रेयता एव देवतात् शतमानं भवति सदा शतेन्द्रिय आयुष्येष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी मनोवांछफलसिद्धिरस्तु भाग्यलक्ष्मी देवी प्रसादसिद्धिरस्तु प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासो बुद्धिपर्यवति